अस्य विषये मम संस्कृतस्य सम्बन्धस्य विषये किञ्चित् वक्तुम् इच्छामि. संस्कृतभाषा मधुरा भाषा अस्ति. यदि न अङ्गीकुर्वन्ति चेत् लघु श्लोकं वदामि. करारविन्देन पदारविन्दम् मुखारविन्दे विनिवेशनम् वटस्य पत्रस्य कुले शयानम् बालं मुकुन्दं मनसा स्मरामि. तस्य श्रवणेन किम् अनुभूतिः भवति? माधुर्यमेव अस्ति वा नास्ति? अस्ति. नो चेत् एतत् शृणोतु. बा बा ब्लाक्. Have you any wood? Yes, sir. Yes, sir. Three bags of wood. That's a mother of a Siva. Ever see seven in a? Mother of a Siva. Ever see seven in a? Mother of a Siva. Yedi, Tasya, Anivartanam, Anyesham, Kesham, Hashaya, Yedi, Karo, Niche, Tatra, Tadeva, Pashyatu. Kimasti? करारविन्देन पदारविन्दं मुखारविन्दे विनिवेशयन् तस्य अनुवादः आङ्ग्लभाषायां कृत्वा परिश्रमं करोतु. तस्य एवस्य माधुर्यं माधुर्यस्य अनुभूतिः. इदानीम् एतादृशकार्यक्रमे उपविश्य किञ्चित् संस्कृतस्य श्रवणम् अनन्तरं संस्कृते प्रथमतया सर्वेपि पूर्वं संस्कृतं प्रायः पठितवन्तः. ये न पठितवन्तः प्रथमतया अद्य दशदिनात्मकशिबिरे एव भागं गृहीत्वा अद्य जनाः भगिनी अन्ये छात्राः अपि अत्र संस्कृतेन एव सम्भाषणं कृत्वा प्रयत्नं कृत्वा किञ्चित् आङ्ग्लभाषा आगच्छति एव प्रयत्नं कृत्वा तत् श्रुत्वा एव महान् सन्तोषः. किमर्थं सन्तोषः? इदानीन्तनकाले एतादृशकार्यक्रमः यत्र संस्कृतभाषायाम् एव प्रचलनं भवति तत् न भवति एव. मम संस्कृतभारत्याः सह संस्कृतेन सह अपि पठन सन्दर्भे गतसप्तवर्षेभ्यः एव मम परिचयः अस्ति. एतादृशशिबिरे एव भागं गृहीत्वा अनन्तरं किञ्चित् संस्कृतस्य आसक्तिः आगत्य पुनः पठनमपि अभवत्. अनन्तरं मम भाग्येन किञ्चित् पाठनमपि गतचतुर्थवर्षेभ्यः पाठनम् अपि करोमि. तथापि अहं निवृत्तः अस्मि. तथापि यदा कदापि कार्यार्थं यत्र कुत्रापि गच्छामि, यदा कदापि अस्माकं कार्यालये मुम्बैनगरे अहं किञ्चित् कन्सल्टेन्सि करोमि, तत्र कार्यालये यदा कदापि संस्कृतभारत्याः यस्य कस्यापि दूरवाणीम् आगच्छति तत्र अस्माकं कृते अस्माकं गणे संस्कृतभाषायामेव सम्भाषणं भवति. संस्कृतभाषायां यदा सम्भाषणं भवति श्रुत्वा न कोऽपि अनन्तरं पृच्छति कस्यां भाषायां भवान् इदानीं सम्भाषणं कृतवान् इति. कस्यां भाषा एव न जानाति. येषां संस्कृतभाषा यः कोऽपि वदति संस्कृतभाषायाम् इदानीं परस्परं सम्भाषणम् अपि भवति वा? संस्कृतभाषा एव न जानाति. तत्र जनानां मध्ये संस्कृतभाषायां सम्भाषणमपि भवति वा? एतादृशी अवस्था अस्ति अस्माकम् एतस्याः भाषायाः. इदानीं पूर्वस्मिन् काले प्रायः द्वादशशतवर्षेभ्यः पूर्वं शङ्कराचार्यः सर्वत्र भारतवर्षे सर्वत्र अटित्वा यत्र कुत्रापि मठानि अपि मठानपि स्थापितवान्. सः वाराणस्यां वा श्रीनगरे वा काश्मीरे वा अनन्तरं द्वारकायां वा यत्र तत्र कुत्र गत्वा आङ्ग्लभाषायां वार्तालापं कृतवान् वा मलयाळं सः मलयाळी आसीत् केरलात् आगतवान् सः मलयाळभाषायां वार्तालापं कृतवान् वा न? तस्य व्यवहारः तस्य भाषणं तस्य संवादः सर्वानपि संस्कृतभाषायाम् एव आसीत्. तावदेव न, द्विशतवर्षात् पूर्वं लार्ड् मक्कुले प्रभु मक्कुले प्रभुः इति श्रुतवन्तः. एतस्य अस्माकम् इदानीन्तन विद्याभ्यासरीत्या स्थापकः मक्कुले प्रभुः इति अस्ति. सः 1830 मध्ये
अत्र आगत्य कोलनी न आसीत् तस्मिन् काले सः भारते सर्वत्र षड् मास पर्यन्तम् अटित्वा सर्वत्र अटित्वा अनन्तरं स्वराज्यं गत्वा तत्र भाषणं कृतवान् सः उक्तवान् भारतराज्ये सर्वत्र अटित्वा यत्र कुत्रापि अहं भैक्ष्यं न दृष्टवान् भिक्षाटनं भिक्षुकाः तत्र न आसन् अहं न दृष्टवान् तत्र अशीति प्रतिशत अधिकाः 80% मोर् जनाः विद्या अभ्यस्ताः आसन् कस्य भाषायां विद्याभ्यासं कृतवन्तः तादृशकाले अग्रभाषायां न स्व मातृभाषायामेव विद्याकरणं कृतवन्तः तथापि संस्कृतं तस्मिन् काले सर्वत्र भारते बहु प्रचुरा आसीत् अनन्तरं 200 वर्षम् अपि न आसीत् एतस्याः भाषायाः दुर्गतिः अस्ति इदानीं संस्कृतश्रवणे अवकाशः एव नास्ति यदा कदापि मन्दिरं गच्छामः तत्र यदि श्लोकस्य वा मन्त्रस्य वा पठनं भवति चेत् तत्र श्रवणस्य अवकाशः तद् स्मृत्वा एव बहिः आगच्छन्ति जनाः तादृशव्यवस्था अस्ति तेन भारतस्य अपि संस्कृतस्य नाशनेन भारतीयसंस्कृतेः नाशः भारतस्य या स्थितिः आसीत् विश्वस्तरे तस्यापि नाशः अभवत् इति इदानीं सर्वे अपि वदन्ति संस्कृत मधुरा भाषा अस्ति कठिना भाषा अस्ति वा नास्ति दशदिनाभ्यन्तरे एव भवन्तः सर्वे अपि इदानीं किञ्चित् संस्कृते वक्तुमपि शक्नुवन्ति यदि मम भाषणे यदा अहं वदामि ये अत्र दशदिनाभ्यन्तरे शिक्षणं प्राप्तवन्तः तत्र अर्थ अवगमने अपि कष्टमस्ति वा नास्ति सर्वमपि जानन्ति किमर्थम् अस्माकं भारतीयानां मूलभाषा भारते प्रान्तीयभाषाः बहवः सन्ति तेषां सर्वेषामपि यदा महोदय उक्तवान् तस्य मूलभाषा संस्कृतमेव अस्ति तस्मादेव अस्माकं भाषायाः रूपान्तराः अभवन् तत्र पदानाम् अर्थः भवति अवगच्छन्ति किन्तु भाषणे किञ्चित् कष्टमस्ति एव किमर्थं तद् न श्रुतवन्तः न पठितवन्तः सम्भाषणं न कृतवन्तः अतेव यदि वयं सर्वे अपि कुर्मः तस्मिन् तादृशे तादृशं कष्टा भाषा नास्ति किन्तु तस्य पठने इदानीं मधुरा इति अहम् एकम् उक्तवान् इतोपि एकं श्लोकं वदामि गोपीभाग्य मधुराग शृङ्गीशो दृधि सन्धिग खर जीवित खाताव गर हाल रसंधरः यदुक्तानि पठितवन्तः वा भवान् पठितः प्रैड् आफ् इण्डिया इति पुस्तकं भवन्तः दृष्टवन्तः वा तत्र न दृष्टवान् तत्र अस्ति एषः श्लोकः एतदपि यदा सः श्लोकः आसीत् तादृशं कृष्णस्य श्लोकः एव गोपीभाग्यः कः गोपीभाग्यः गोपीनां भाग्यः कृष्णः एव गोपीनां भाग्यः मधुप्रातः मधुसूदनः मधु इति अश्वस्य नाशकः एवमेव श्लोकः अस्ति किन्तु तत्र एतस्य श्लोकस्य वैशिष्ट्यमस्ति किमस्ति तत्र वैशिष्ट्यं यदि तत्र किमपि भवानेव वदतु किमपि तत्र एन्क्रिप्टेड् अस्ति तत् एन्क्रिप्शन् अस्ति तत्र यदि तद् अनुष्टुप् श्लोकः इति वदति यस्मिन् श्लोके प्रत्येकस्य पादे अष्ट अक्षराणां योजनमस्ति एवं द्वात्रिंशत् अक्षराणि सन्ति तत्र अस्मिन् श्लोके एतद् द्वात्रिंशत् अक्षराणि गणितशास्त्रे पै इति सङ्ख्यायाः 32 decimals अस्ति तत्र एतादृशी व्यवस्था अन्यभाषायामपि कर्तुं शक्नुमः किञ्चित् संस्कृते सरलतया कर्तुं शक्नुमः तत्र किम् आवश्यकं बुद्धिः आवश्यकं ज्ञानम् आवश्यकं पाण्डित्यम् आवश्यकं सर्वमपि आवश्यकमेव किन्तु तदस्ति चेत् एतस्यां भाषायाम् एतादृशं ज्ञानं स्थापयितुं शक्नुवन्ति तत्र स्थापितमपि अस्ति कठिनभाषा अस्ति किमर्थं कठिना वर्तते एतत् बुद्धिमन्तान् कृते भवन्तः सर्वेपि बुद्धिमन्तः एव खलु यदि सरला भाषा अस्ति सरलता किमपि अस्ति तत्र वयं सर्वेपि कर्तुं शक्नुमः यदि बुद्धिमन्तः एतादृशभाषां पठित्वा तत्र लाभमपि तादृशं भवति उदाहरणम् एकमेव अहम् उदाहरणम् इतोपि वदामि एकः प्रोफेसर् ब्लूम्बर्ग् इति
अमेरिका अमेरिकायाः भाषा वैज्ञानिकः लिंग्विस्ट सः भाषा विषये रिसर्च करोति सः वदति पाणिनी महर्षि इति सुलभः पाणिनी महर्षिः तस्य प्रसिद्धिः का अष्टाध्यायी इति संस्कृत व्याकरणस्य ग्रंथकारः पाणिनी महर्षिः तस्य एतस्य ग्रंथस्य विषये एषः महोदयः प्रोफेसर ब्लूमबर्ग वदति अष्टाध्यायी इज द टॉप मोस्ट एग्जांपल ऑफ ह्यूमन इंटेलिजेंस ह्यूमन इंटेलिजेंस तस्य सर्वोत्तर उदाहरणमस्ति अष्टाध्यायी इति तत् ग्रंथस्य विधानं तद् मनुष्य बुद्धेः अत्यंत उदात्त उदाहरणं इति वदति किमर्थं वदति संस्कृत व्याकरण विषये अष्टाध्यायी संपूर्णं अस्ति कंप्लीट कॉम्प्रिहेंसिव तस्य प्रत्येकस्य विषयस्य यत् किमपि न त्यक्तमस्ति तत्र तथापि बहु कन्सैस् अस्ति चतुस्सहस्र मितं श्लोकाः सूत्राणि सन्ति तत्र सूत्र एव न तु तत्र वाक्यानि तत्र यदि पश्यति चेत् 40-50 पेजस् पुडे पुस्तके तत्र ग्रन्थस्य लेखनमपि कर्तुं शक्नुमः तादृशं विषयं सम्पूर्णतया मनुष्यबुद्धेः कर्तुं शक्नोति वा इति तस्य मनसि सन्देहः अदेव एषः मनुष्यबुद्धेः उदात्तम् उदाहरणमिति एषः इण्डियन् प्रोफेसर् कोऽपि न वदति संस्कृतपण्डितः न वदति एषः एतादृशं रिसर्च् कृत्वा सः वदति तादृशी प्रभावी अस्ति एषा भाषा तादृशं ज्ञानं सूक्ष्मरूपेण सूत्ररूपेण स्थापयितुं लेखितुं तत्र शक्तिः अस्ति अत एव गोपीभाग्यमधुव्रातः इति कोऽपि पण्डितः सः एतत् न उक्तवान् ऐ हव् डिस्कवर्ड् पै इति न उक्तवान् पुरातनकाले यदा कदापि एतस्य लेखनं कृत्वा तत्र स्थापितवान् कः स्थापितवान् इति न जानामि कृष्णस्य श्लोकः अस्ति इति ये कोऽपि वदति अनन्तरं बुद्धिमतः चिन्तयति अत्र किम् अस्ति इति तत्र दृष्ट्वा तद् एन्क्रिप्शन् यदि एन्क्रिप्शन् तत् फार्मुला किमस्ति इति जानाति चेत् ओ यतः एषः पै इति सङ्ख्यायाः 32 डेसिमल् अत्र स्थापितमस्ति इति वदामि तादृशं सामर्थ्यम् अस्यां भाषायाम् अस्ति तदेव न यदा महोदय उक्तवान् संस्कृतभाषा इत्युक्ते ज्ञानभण्डागारः अर्थः अभवत् इस् द रेपोसिटरी आफ् आल् नालेज् वाट् एवर् इस् टु बी नोन् इट् इस् देर् वेदाः कस्यां भाषायाम् अस्ति शास्त्राणि कस्यां भाषायाम् अस्ति स्मृतयः कस्यां तत्र ज्ञानमेव स्थापितमस्ति उदाहरणं मित्रोदाधार एकस्य वेदमन्त्रे मित्रोदाधार पृथिवी उदद्याम् ये कोऽपि प्रतिदिनं मन्त्रं वदन्ति तत्र अस्ति मित्रः कः मित्रः इत्युक्ते सूर्यः दाधार दधाति धरति पृथिवीम् उदद्यां द्यौ इत्युक्ते ग्रहाः ये ग्रहाः सन्ति भूमिं च मित्रः धरति सौरयूथस्य निर्णयं तत्र तस्मिन् श्लोक तस्मिन् पदे एव अस्ति कथं मित्रः कृष्टि आकर्षणसिद्धान्तमपि तत्रैव दत्तमस्ति ये पण्डिताः सन्ति ये बुद्धिमन्तः सन्ति तादृशं सूत्रपदानि उपयुज्य तत्र सर्वमपि वक्तुं शक्नुमः ज्योतिषशास्त्रमिति अस्ति ज्योतिषशास्त्रम् अहं यत्र कुत्रापि पठितवान् वेदाङ्गरूप वेदाङ्गतया यद् ज्योतिषशास्त्रमस्ति तत्र कति श्लोकाः सन्ति इति चिन्तयति प्रायः 30-40 श्लोकाः एव तत्र सन्ति तादृशसूत्रेषु तादृशश्लोकेषु एतत् विस्तृतं ज्योतिषशास्त्रम् अस्मिन् अस्माकं राज्ये प्रचोदनम् इति एव न एतादृशशास्त्राणां विवरणं विस्तरणं तादृशसूत्रेषु तादृशलघुग्रन्थेषु तादृशं ज्ञानं तत्र स्थापितमस्ति संस्कृतज्ञानं विना ज्ञानेन विना तेषाम् अवगमनमपि कष्टम् अत एव संस्कृतपठनेन बहु लाभं भवति इति अहं चिन्तयामि यदि पाणिनिमहर्षेः एव अष्टाध्याय्याम् इति तदेव वदामि चेत् यदि सूत्राणि प्रति सूत्रं प्रथमसूत्रमारभ्य यदि पूर्णं पठति चेत् मेधाशक्तेः वर्धनं भवति इति सः एव महोदय वदति मेधाशक्तिः इत्युक्ते तत्र आङ्ग्लभाषायां तस्य अनुवादनमपि कष्टमेव ग्रन्थे यत्
लिखितमस्ति तस्य अर्थग्रहणशक्तिः इति वदामः तदेव मेधाशक्तिः बुद्धेः किञ्चित् विभागः यदि तद् तादृशमेव पठन्ति चेत् तस्य सूत्राणां पठनं सम्यक् करोति चेत् अस्माकं मेधाशक्तेः वर्धनं भवति बुद्धिशक्तेः वर्धनं भवति एतस्य भाषायाः पठनेन समग्र उद्धरणं भवति स्वस्य बुद्धेः अपि इति सः महोदय एव तत्र इदाहम् उक्तवान् महासन्तोषः उपविश्य कार्यक्रमं दृष्ट्वा अग्रे अपि सर्वे अपि संस्कृत इच्छायाः पुनः पूरणं करोतु अग्रे संस्कृतमातुः भारतमातुः अपि संस्कृतस्य वर्धनं तस्य राष्ट्रनवोत्थानाय आवश्यकमिति अहं चिन्तयामि भवन्तः अपि तादृशं यथाशक्ति कार्यं कुर्वन्तु सर्वेषां शुभाशयाः अन्तिमः प्रदेशः कार्यक्रमः